ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच शिशुपालस्य शाल्वस्य पौण्ड्रकस्यापि दुर्मतिः परलोकगतानां च कुर्वन् पारोक्ष्यसौहृदम् एकः पदातिः संक्रुद्धो गदापाणिः प्रकम्पयन् पद्भ्यामिमां महाराज महासत्त्वो व्यदृश्यत तन्तथा यान्तमालोक्य गदामादाय सत्वरः अवप्लुत्य रथात् कृष्णः सिन्धुं वेलेव प्रत्यधात् गदामुद्यम्य कारोषो मुकुन्दं प्राह दुर्मदः दिष्ट्या दिष्ट्या भवानद्य मम दृष्टिपथं गतः त्वं मातुलेयो नः कृष्णमित्रध्रुङ्मां जिघांससि अतस्त्वां गदया मन्दहनिष्ये वज्रकल्पया तर्ह्यानृण्यमुपैं यज्ञमित्राणां मित्रवत्सलः बन्धुरूपमरिं हत्वा व्याधिं देहचरं यथा एवं रोक्षयेस्तु दन्वाक्यैः कृष्णन्तोत्रैरिव द्विपम् गदया ताडयन्मूर्ध्नि सिंहवद्व्यनदच्च सः गदयाभिहतोऽप्याजौ न च चालयदूद्वः कृष्णोऽपि तमहन् गुर्व्या कौमोदक्यास्तनान्तरे गदा निर्भिन्नहृदय उद्वमन् रुधिरं मुखात् प्रसार्य केशवाः पुङ्घ्रेन्धरण्यान्यपतद्व्यसुः ततः सूक्ष्मतरं ज्योतिः कृष्णमाविशदद्भुतं पश्यतां सर्वभूतानां यथा चैद्यवधे नृप विदूरथस्तु तद्भ्राता भ्रातृशोकपरिप्लुतः आगच्छदसि चर्मभ्यामुच्छ्वसस्तज्जिघांसया तस्य चापततः कृष्णश्चक्रेण क्षुरनेमिना शिरोजहार राजेन्द्रसकिरीटं सकुण्डलम् एवं सौभं च शाल्वं च दन्तवक्त्रं सहानुजम् हत्वा दुर्विषहानन्यैरीडितः सुरमानवैः मुनिभिः सिद्धगन्धर्वैर्विद्याधरमहोरगैः अप्सरोभिः पितृगणैर्यक्षैः किन्नरचारणैः उपगीयमानविजयः कुसुमैरभिवर्षितः वृतश्च वृष्णिप्रवरैर्विवेशालङ्कृतां पुरीम् एवं योगेश्वरः कृष्णो भगवान् जगदीश्वरः ईयते पशुदृष्टेनान्निर्जितो जयतीति सः श्रुत्वा युद्धोद्यमं रामः कुरूणां सह पाण्डवैः तीर्थाभिषेकव्याजेन मध्यस्थप्रययौ किल स्नात्वा प्रभासे सन्तर्प्य देवर्षिपितृमानवान् सरस्वतीं प्रतिस्रोतं ययौ ब्राह्मणसंवृतः पृथूदकं बिन्दुसरस्त्रितकूपं सुदर्शनं विशालं ब्रह्मतीर्थं च चक्रं प्राचीं सरस्वतीं यमुनामनुयान्येव गङ्गामनु च भारत जगामनैमिषं यत्र ऋषयः सत्रमासते तमागतमभिप्रेत्य मुनयो दीर्घसत्रिणः अभिनन्द्य यथा न्यायं प्रणम्योत्थाय चार्चयन् सोऽर्चितः सपरिवारः कृतासनपरिग्रहः रोमहर्षणमासेनं महर्षेः शिष्यमैक्षत अप्रत्युत्थाजिनं सूतमकृतप्रह्वणाञ्जलिम् अध्यासीनं च तान् विप्रांश्चुकोपोद्वेक्ष्य माधवः कस्मादसाविमान् विप्रानध्यास्ते प्रतिलोमजः धर्मपालांस्तथैवास्मान् वधमर्हति दुर्मतिः ऋषेर्भगवतो भूत्वा शिष्योऽधीत्य बहूनि च सेतिहासपुराणानि धर्मशास्त्राणि सर्वशः अदान्तस्याविनीतस्य वृथा पण्डितमानिनः न गुणाय भवन्ति स्म नटस्येवाजितात्मनः
एतदर्थो हि लोकेऽस्मिन्नवतारो मया कृतः वध्या मे धर्मध्वजिनस्ते हि पातकिनोऽधिकाः एतावदुक्त्वा भगवान् निवृत्तो सद्वधादपि भावित्वात्तङ्कुशाग्रेण करस्थेनाहनत्प्रभुः हा हेतिवादिनः सर्वे मुनयः खिन्नमानसाः ऊचुः सङ्कर्षणं देवमधर्मस्ते कृतः प्रभो अस्य ब्रह्मासनं दत्तमस्माभिर्यदुनन्दन आयुश्चात्माक्लमन्तावद्यावत्सत्रं समाप्यते अजानतैवाचरितस्त्वया ब्रह्मवधो यथा योगेश्वरस्य भवतो नाम्नायोऽपि नियामकः यद्येतद्ब्रह्महत्यायाः पावनं लोकपावन चरिष्यति भवान् लोकसङ्ग्रहोऽनन्यचोदितः श्रीभगवानुवाच करिष्ये वधनिर्वेशं लोकानुग्रहकाम्यया नियमः प्रथमे कल्पे यावान् स तु विधीयताम् दीर्घमायुर्वतैतस्य सत्त्वमिन्द्रियमेव च आशासितं यत्तद्ब्रूत साधये योगमायया ऋषय ऊचुः अस्त्रस्य तव वीर्यस्य मृत्योरस्माकमेव च यथा भवेद्वचः सत्यं तथा राम विधीयताम् श्रीभगवानुवाच आत्मा वै पुत्रवुत्पन्न इति वेदानुशासनम् तस्मादस्य भवेद्वक्तायुरिन्द्रियसत्त्ववान् किं वः कामो मुनिश्रेष्ठा ब्रूताहङ्करवाण्यथ अजानतस्त्वपचितिं यथा मे चिन्त्यतां बुधाः ऋषय ऊचुः इल्वलस्य सुतो घोरो बल्वलो नाम दानवः सदूषयति नः सत्रमेत्यपर्वणि पर्वणि तं पापं जहिदाशार्हतन्नः शुश्रूषणं परम् पूयशोणितविन्मोत्रसुरामांसाभिवर्षिणम् ततश्च भारतं वर्षं परीत्य सुसमाहितः चरित्वा 12 मासांस्तीर्थस्नायी विशुध्यसे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे बलदेवचरित्रे बल्वलवधोपक्रमो नाम 870तमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।